दुर्गायै नमः। अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः। ध्यानम्। खड्गं चक्रगदेषु चापपरिघान् शूलं भूषिण्डीं शिरः शङ्खं समदतिं करैस्त्रिनयनां सर्वाङ्गभूषावृतां लीलास्मद्युतिमास्य पाददशगां सेवे महाकालिकां यामस्तोत्सपिते हरुकमलजो हन्तुं मधुं कैटभम्। विनियोगः। ओम प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदः स्वरूपं श्री महाकाली प्रीत्यर्थे प्रथमचरित्र जपे विनियोगः। ओम नमः चण्डिकायै। ओम अयं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तरात् गतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचिषेन्तरे पूर्वं चैत्रवंश समुद्भवः सुरथो नाम राजा भूत् समस्ते सिद्धिमण्डले तस्य पालयतः सम्यक् प्रजा पुत्रा निवोरसान् बुभुवुः शत्रवो भूपा कोला विध्वंसिनस्तदा तस्य तैरभवत् युद्धमति प्रबलदण्डिनः न्यूनैरपि शतैर्युद्धे कोला विध्वंसिभिर्जितः तथा स्वपुरमायातो निजदेशाधिपो भवत् आक्रान्तः सः महाभागस्तै तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं जह्प्रयितं तत्रापि स्वपुरे ततः ततो मृगाया व्याजेन्न हृतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगाम गहनं वनं स तत्राश्रममद्राक्षेद द्विजवर्यस्य मेधसः प्रशान्तस्वावदाकिरणं मुनिशिष्योपशोभितम् तस्थौ किञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरस्तस्मिन् मुनिवराश्रमे सोचिन्तयत् तदा तत्र ममत्वा कृष्णचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शिरोहस्ति सदा मदः मम वैरीवशं यातः कान् भोगानुपलप्यसे ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्या कुर्वन्त्यन्यमहीभृताम् असम्यव्ययशीलैस्तै कुर्वद्भिस्ततं व्ययं सञ्चितः सोऽतिदुःखेन भयक्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्रासमाभ्यासे वैषमेकं ददर्शसः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः सशोक एव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्णवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच शतं वैश्यः प्रश्रयावनतो नृपं वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नोऽधीनां कुले पुत्रदारिनिरस्तस्य धनलोभादसाधुभिः विहीनस्य धनिर्दारैः पुत्रदारादाय मे धनम् वनमभ्यागतो दुःखी निरस्तस्याप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तं स्वजनां च दाराणां च अत्र संस्थितः किं नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ता किं नु ते सुतः कथं ते किं नु सद्वृत्ता दुर्वृत्ता किं नु मे सुतः राजुवाच ऐर्निरस्तो भवाल्लुब्धे पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसं वैश्य उवाच एवमेतद्यथा प्राह भगवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः ऐसन्त्यज्य पितृस्नेहं धनुर्लुब्धैर्निराकृतः पतिस्वजनाहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दुर्मनस्यं च जायते करोमि किं यन्न मनस्ते स्वप्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्तो सहितो विप्र तं मुनिं समुपस्थितो समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा तु तो यथा न्यायं यथार्हं तेन भमिदम्
उपविष्टो कथा काचित् चक्षुतुर्वेश्य पार्थिवो राजवाच भगवस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः सचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितो दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसो तत्किमे तन्महाभागयन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तुर्विषयगोचरे विषयाश्च महाभाग यान्ति चैवं पृथक् पृथक् दिग्बान्धा प्राणिनः केचित् रात्रबन्धास्तथा परे केचित् दिवा तथा रात्रो प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजः सत्यं किन्तु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत यतथोभयोः ज्ञानेऽपि सति पश्येतान् पतङ्गान् छ वचन्सुषु कणमोक्षादृतान् मोहात् पीड्यमानानपेक्षुधा मानुषा मनुजव्याघ्र साभिलाषासुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातितः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरस्यैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृजते विश्वं जगदे तच्चराचरम् सैषा प्रसन्ना व्रता नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरी राजवाच भगवान् का हि सा देवी महामायेति मां भवान् भगवान् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मस्यश्च किं द्विजा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बरः ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यथा विष्णुजगत्ये कारणविकृते आश्चर्यस्य समभजत् कल्पान्ते भगवान् प्रभो तदा द्वारवशो वसुरो घोरो विख्यातो मधुकैटभो विष्णुकर्णमलद्भूतो हन्तुं ब्रह्माणमुद्यतो स नाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरो चोग्रो प्रसुप्तं च जनार्दनं दृष्ट्वा वयोनिद्रां तामेकाग्रह हृदयस्थितः बबोधनार्थाय हरिनेत्रा कृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसा प्रभो ब्रह्मोवाच त्वं स्वहा त्वं सुधादे त्वं हि वषट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रस्थिता नित्या यानुच्चार्या विशेषतः त्वमेव संज्ञां सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्प्राल्यते देवी त्वमत्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगत् तोस्य जगन्मये महाविद्या महामाया महामेध महास्मृति महामुवाच भगवती महादेवी महाश्री प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च कदारुणा त्वं श्री त्वं ईश्वरी त्वं हि त्वं बुद्धिर्बोधलक्षणा लज्जा कुशितता तुष्टित्वं शान्ति शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भुषुण्डी परिघायुधा सौम्य सौम्यतरा शेषा सौम्याभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदसदवाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं हि किं स्तूयसे सदा यया त्वया जगत्स्रष्टा जगत्पाप्यति यो जगदसोऽपि निद्रावशं नीता कस्त्वं स्तोतुमीहेश्वरी विष्णु शरीरग्रहण महामीशान एव च करितास्ते यतोस्तस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावे स्वये रुदारदेवी संस्तुता
मोहायैर्तो दुराधर्षा वसुरो मधुकैटभो प्रबोधं जगत्स्वामी नियतामच्युतो लघु बोधस्स क्रियतामस्य हन्तुमेतो महासुरो ऋषिरुवाच एवं सुधा तदा देवी तामसितरवेधसा विष्णु प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रस्य नासिका बाहुर्हृदयेभ्यस्तथो रसः निगम्य दर्शने तस्थो ब्रह्मणो व्यक्तजन्मनः उतस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकर्णवेहि शयनात् ततः सदृशे सतो मधुकैटभौ दुरात्मान बधिवीर्यपराक्रमो क्रोधरक्ते क्षणा वक्तुं ब्राह्मणं जनितोद्यमो समुत्थाय ततस्ताभ्यां युधे भगवान् हरिः पञ्चवर्षास्त्राणि बाहु प्रहरणो विभो तावप्यतीवलोन्मत्तो महामाया विमोहितो उक्तवन्तो वरोस्मद्दो ब्रीयतामिति केशवं श्रीभगवानुवाच भवेताद्यतामद्य मे तुष्टो मम बद्ध्या बुभावपि किमन्येव वरेणात्र एतद्वद्धिवृतं मया ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगद्विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जैन यत्रोर्वि सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्ता भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयोः एवमेष समुत्पन्ना ब्राह्मणा संस्था स्वयं प्रभावमस्या दिव्यास्तु भूय शृणु वदामि ते अयम् ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथमः अथ द्वितीयोऽध्यायः ध्यानम् ॐ अक्षस्रक्पराशुं गधेषु कुलीशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च तदतिं हस्ते प्रबालप्रभां सेवे शैरिभामर्दिनी मिह महालक्ष्मीं सरजस्थिताम् ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा महिषेश्वरनामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रोऽभून्महिषासुरः ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेषा गरुडध्वजो यथावृतं वयो तद्वन्न महिषासुरचेष्टितं तृतीयसा कथयामासुरदेवाधिभवविस्तरम् सूर्येन्द्राग्न्यानिलेन्दूनां यमस्य वर्णस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतत् वः कथितं सर्वममराश्रीविचेष्टितं शरणं वः प्रपन्नास्मो वदस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकार कोपं शम्भुश्च भ्रूकुटिकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदतना ततः निश्चक्राम महत्तेजो ब्रह्मण संग्रस्य च अन्येषां च देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छता अतीव तेजसा कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र ते तत्तेजः सर्वदेव शरीरजम् एकस्तं भून्नारी व्याप्तलोकत्रयं द्विषा यदभूत्साम्भवं तेजस्तेना जायत तन्मुखं यमेन चाभवन् केशा वहवो विष्णुतेजसा सौम्येन तनयोर्युग्मं मध्यं च इन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवि ब्राह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां चकराङ्गुल्यः कौवेरेण च नासिका तस्यास्तु दन्तः सम्भूता प्रजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावक तेजसा भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनीलस्य च अन्येषां च देवानां समवस्तेजसां शिवा तथा समस्तदेवानां तेजो राशि समुद्भवां तां विलोक्यमुदं प्रापु रमरामः सार्दितः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणस्य शक्तिं ददौ तस्यै उदासनः मारुतो दत्तवान् शापं बाणपूर्णे तथे सुधे वज्रमिन्द्रः समुत्पाद्य कुलीसादमराधिपः ददौ तस्यै सहस्राक्षो घटामैरावताद् गजात्
कालदण्डाद्यमो दण्डं पाशं चाम्बूपतिर्दधौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुं समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालस्य दत्तमान् खड्गं तस्याः शर्म च निर्मलं शिरोदश्यामलं हारमजरे च तथाम्बरे चार्चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलो तद्वद ग्रैवेयाकमनुत्तमम् अङ्गुलीयकरत्नानि समस्ताङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं च अतिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दर्शनम् अम्बालां पङ्कजां मालां शिरस्यूरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सूरया पानपात्रं धनाधिपः शेषस्य सर्वनागेषु महामणिविभूषितं नागहारं ददौ तस्यै दत्ते यः पृथिवीमिमाम् अन्यैरविसुरैर्देवे भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः चाट्टहासं मुहुर्मुहुः तस्या नादेन घोरेण कृष्णमापुरितं नभा अमायतानि यति महता प्रतिशब्दो महानभूत् चक्षुभु सकला लोकाः समुद्राः सकम्पिरे सचाल वसुधा सेलुः सकला समहीधरा जयति देवा समुधा तामुचु सिंहवाहिनीं तुष्टुर्मुनयश्चैनां भक्ति नम्रात्ममूर्तयः दृष्ट्वा समस्तं संशुद्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्थोरुदायुधा आकिमेतदिति क्रोधा दाहस्य महिषासुरः अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः तदर्श ततो देवीं व्याप्तलोकत्रयं दिशा पदाकान्यानुभवनं किरीटोक्खिताम्बरां क्षोभिता शेषपातालां धनुर्जानि स्वनेनतां दिशो भुजसहस्रेण समन्ताद्व्याप्तसंस्थितां तथा प्रवृत्ते युद्धं तया दिव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादिपीतदिगन्तरं महिषासुरसेनानि शिक्षुराख्यो महासुरः युधे चामरस्सान्ये चक्षुरङ्गबलान्वितः रथानामयुतैर्षड्भिर्हृदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः 50 नियुतैरशीलोमा महासुरः अयुतानां शतैः षड्भिर्वास्कलो युधे रणे गजवादिसहस्रैघै रणैकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन् युध्यता बिडालाख्यो युतानां च 50 युधे संयुते संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतसो रथनागहैर्वृतः युधो संयुगे देव्या सह तत्र महासुरः कोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्र भून्महिषासुरः तोमरैर्भिन्दिबालैः शक्तिभिर्मुसलैस्तथा युधो संयुगे देव्या खड्गे परशुपट्टिशैः केचित् चिक्षिपुः शक्तिः केचित् पाशस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तु प्रचक्रमुः सापि देवी ततस्तानि शास्त्राण्यस्त्राणि चण्डिका लीलयैर्व प्रचिच्छेदः निर्शास्त्राणि वर्षिणीः अनयानायस्तत्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचा सुरदेहेषु शास्त्राण्यस्त्राणि चैश्वरी सोऽपि क्रुद्धोऽधुता शटो देव्या वाहनकेसरी सचार सुरसैन्यस्तु वनेष्वीबहुदासनः निःश्वसान् मुमुचे याश्च युद्धमानरणिम्बिका त एव सद्य सम्भूता गणः शतसहस्रशः युधेस्ते परशुभिर्भिन्दिपालासिपट्टिशैः नाशयन्त्यो सुरगणान् देवी शक्त्योपबृंहिताम् अवादयन्ता पटहान् गणः शङ्खस्तथा परे मृदङ्गाश्च अथैवान्ये तस्मिन् युद्धे महोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिः शतशो निजघान महासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भुवि पाशेन बद्धा चान्यानकर्षयत केचिद् विधा कृतस्तीक्ष्णे खड्गपाशैस्तथा परे
विपोथिता निपातेन गदया भुविशेरते विमुष्य केचिद्रुधिरं मुसलेन भृशं हता केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तरा सरौघेन कृता केचिद्रणाजिरे सेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनः केचांसिद्बाहवस्थिन्नाग्रीवास्तथा परे शिरांसि पेतुरन्येषा मन्ये मध्ये विदारितः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यं महासुरः एकबाभाक्षिचरणः केचिद्देव्या द्विधा कृता छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिता कबन्धायुधुर्देव्या गृहीता परमायुधा नृतुश्चापरे तत्र युद्धे तुर्यलयाश्रितः कबन्धात् छिन्नशिरसा खड्गशक्तिर्दृष्टिपाणयः तिष्ठे तिष्ठति भासन्तो देवी मन्ये महासुरः पातितो रथनागाश्वैर्रसुरैः स वसुन्धरा आगम्य साहवत् तत्र यत्राभूत् स महारणः शोणितोघा महानघ नद्यः सद्यस्तत्र प्रशुश्रुवुः मध्ये चासुरसैन्यस्तुन्यस्य पर्णासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्येक्षयं तथा वह्निस्त्रीणदारु महाश्रयं स च सिंहो महानाद मुत्सृजन् धृतकेसरः शरीरेभ्यो महामरारीणा मसूनिव विचिन्वति देव्या गणैस्तत्र कृतं युद्धं महासुरैः यथेषां तुतुसुरदेवा पुष्पवृष्टिमुमुचो दिभिः। ओम श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुर सैन्यवधो नाम द्वितीयः। अथ तृतीयोऽध्यायः ध्यानम्। ओम उद्यत भानुसहस्रकान्ति मरुणच्छोमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामतीमभीतिम्बरं हस्ताब्जरदतिं त्रिनेत्रा विलसद वक्त्रारविन्द्राश्रयं देवीं बद्धहिमां सुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ओम ऋषिरुवाच निहन्नमानं तत्सैन्यमवलोक्य महासुरः सेनानीशिक्षुरः कोपाद्ययो योद्धुमथाम्बिकां सा देवीं सर्वर्षेण बवर्ष समरेश्वरः तथा मेरुगिरिः शृङ्गं तयो वर्षेण तो यदः अस्य छित्त्वा ततो देवी लीलैव शरोत्करान् जघान दुर्गान् वाणैर्यन्तरां चैव वाजिनां चिच्छेद च धनुः सद्यो ध्वजं चाति समुश्रितं विव्याथ चैव गात्रेषु छिन्नधन्वा नर्मासुगैः सछिन्नधन्वा विरथो हतस्वा हतसारथिः अव्यधावतां देवीं खड्गचर्मधरोऽसुरः सिंहमाद्य खड्गेन तीक्ष्णधारेण मूर्धने आजघान भुजे सव्ये देवीमप्यतिवेगवान् तस्या खड्गो भुजं प्राप्य बफाल नृपनन्दनः ततो जग्राह शूलं च कोपादरुणलोचनः छिक्षेव च ततस्तत्तु भद्रकाल्यं महासुरः ज्वाज्वल्यमानं तेजोभिः रविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतत्शूलं देवी शूलमभुञ्चत तत्शूलं तदा तेन नीतं च स च महासुरः अतस्मिन् महावीर्ये महिषस्य समुपतौ आजगाम गजारूढः सामरस्त्रिदशार्दनः सोऽपि शक्तं मुमोचाथ देव्यस्तामम्बिकादुत्कृतं हुङ्काराभीतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदभिः साक्षितं छिनदस्तदा सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युधे तेनोच्चैस्त्रिदशारिणा युद्धमानो ततस्तौ तु तस्मान्नागान् महाङ्गतौ युधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् समुत्पत्य निपत्य च मृगारिणा परप्रहारेण शिरश्चामरस्य पृथक्कृतम् उदग्रस्य रणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैस्सैव करालस्य निपातितः देवी क्रुद्धगदा पातिर्षूर्णयामास चोद्धतं धतं भास्कालं भिन्दिपालेन बाणेस्त्राभ्रं तथान्धकम् उग्रस्य मृगवीर्यं च तथैव च महाहनुम्
त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्य सिनाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं सोऽभौ शरनिन्येयमक्षयम् एवं सिंक्षीयमाणे तु स्वसैन्ये महिषासुरः महिषेण स्वरूपेण त्रासयामास तान् गणान् काश्चित् तुण्डप्रहारेण शूराक्षेपैस्तथा परान् लाङ्गुलताडितासान्यस्त्रिङ्गाभ्यां च विदिरातिरान् वेगेन काश्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानिकमभ्यधावतसोऽसुरः सिंहं हन्तुं महादेव्या क्रोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्याक्षुराक्षोणमयितलः शृङ्गाभ्यां पर्वतानुश्चान् चिक्षेप च ननाद च वेगभ्रमणवीक्षोणा महितस्य व्यसिर्यत् लाङ्गुलेन हतस्सान्धि प्लावयामास सर्वदा धृतशृङ्गविभिन्नाश्च खड्गं ययुर्धना श्वासानिलास्तासतसो निपेतुर्नभसो चला इति क्रोधसमाविन्दुमात मा पतन्तं महासुरं दृष्ट्वा च चण्डिका कोपं तद्वधाय तथा करोत् साक्षिप्त्वा तस्य वै पाशं तं बबन्धमहासुरं तत्याज महिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहोऽवद सद्यो यावत् तस्याम्बिकाशिरः छिन्नति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवासु पुरुषं देवी चिक्षेद सायकैः तं खड्गमर्षगचर्मणा सार्धं ततः सोऽहुन्महागजः करेण च महासिंहं तं चकर्ष गजगर्ष जगर्ष च कर्षतस्तु करं देवी खड्गेन निरकृन् ततो महासुरो भूयो महिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं तथा क्रुद्धा जगन्माता चण्डिकात्मानमुत्तमं पपो पुनश्चैव जहासारुणलोचना नर्दचासुर सोऽपि बलवीर्य मदोद्धतः भीषणाभ्यं च चिक्षेप चण्डिकां प्रति भूधरान् सा च तान् प्रति तास्तेन चूर्णयन्तीं सरोत्करे उवाच तं मदोद्धूत मुखरागाकुलाक्षरं देवी उवाच गर्ज क्षणं मूढ मधो यावत् पिबाम्यहं मया त्वयि हतेऽत्रैव गर्जिष्यन्त्यासु देवता ऋषिरुवाच एवं मुक्त्वा समुत्पत्य सारुडा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैन मताडयत ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासो युद्धमानो महासुरः तया महासिना देव्या शिरश्छित्वा निपातितः ततो महाकृतं सर्वं दैत्यसैन्यं ननाश ततः प्रहर्षं च परं जग्मुः सकला देवतागणः तुष्टुपुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नन्दितुश्चाप्सरोगणः। ओम श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरवधो नाम तृतीयः अथ चतुर्थोऽध्यायः। ध्यानम् ओम कालाभ्राभं कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करेरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिदशप्रवृतां सेवितां सिद्धिकामैः। ओम ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरा रिबले च देव्या तां तुष्टुभो प्रणतिनम्र शिरोधरां सा वाग्भिः प्रहर्ष पुलपोद गमचारुदेहः देव्या यया तमिदं जगदात्मशक्त्या निश्चयेन देवगणशक्ति समूहमूर्त्या तामम्बिकामखिलदेव महर्षि पूज्यां भक्त्या नदास्म विदधातु शुभानि शानः। यस्या प्रभावमतुलं भगवान् अनन्तो ब्रह्मा हरस्य नहि वक्तुमलं बलं च सा चण्डिका किल जगत्परिपालनाय नाशाय च शुभभयस्य मतिं करोतु।
या श्रीः स्वयं सुकृतिनां भवने स्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजना प्रभवस्य लज्जा तां त्वां नतः स्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमम चिन्त्यमेतत् किं चातिवीर्यमसुराक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु दिव्यसुरदेवगणादिकेषु हेतु समस्त जगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदं सभूता मव्याकृता हि परमाकृति प्रकृतिस्त्वमाद्या यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पृथ्वीगणस्य च तृप्तिहेतु रुच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रतात्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारे मोक्षार्थिभिर्मुनिभिरस्तमसमस्तदोषैर्विद्याशिषा भगवते परमाहि देवी शब्दात्मिका सुविमलैर्यजुषां निधानमुद्गीतराम्या पदपाठवतां च साम्नां देवी त्रये भगवते भवभावनाय वार्ता सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गा भवसागर नौरसंगा श्रीकैटभारी हृदयैककृताधिवासा गौरी त्वमेव शशिमौलिका लिकृता प्रतिष्ठा ईषत्सहास ममलं परिपूर्णचन्द्र विभ्वानुरानुकारि कनकोत्तम कान्तिकान्तम् अत्युद्भुतं प्रहृतमातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु ते कुपितं भ्रुकुटीकरालमुद्यत्साङ्ग सदृशच्छवियन्न सद्यः प्राणान् मुमोच महिषस्तव तदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवति भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यमदस्तमेतत् नीतं बलं सविफलं महिषासुरस्य तेषां मता जनपदेषु धनानि तेषां यशांसि न सीदति धर्मवर्गः धन्यास्त एव निभृतात्मजभृत्यधारा येषां सदाभ्युदया भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्माण्यन्यात्यधृतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादाल्लोकत्रयेऽपि फलदाननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्थे स्मृता मतिमति वसुभां ददासि दारिद्र्य दुःख भयहारिणिका तदन्या सर्वोपकार करुणाय सदा अर्धचित्ता एभिर्हतिर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नून्न महितान् विनिहंसि देवे दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वास्वरानरि सुयद प्रहीणोऽसि शस्त्रं लोकान् प्रयान्तु रिपवो हि शत्रुपूता इत्थं मतिर्भवत्यस्वपितेऽसि सातेति साध्वी खड्गप्रभानिकरावस्फुरणेस्तथो गृहे शूलाग्रकान्ति निवहेन दृशोऽसुराणां यन्नागता विलयमंसुमन्तिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तदृत्तशमनं तव देवि शीलं रूपं दधेतदविचिन्त्य मतुल्यमन्ये वीर्यं च हन्त्रे हृतदेव पराक्रमाणां वैर्येष्वपि प्रकटितैव दया त्वयेत्थम् केनोपमा भवति तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्रचित्ते कृपा समरा निष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिमं रिपुगणा
भवमप्यपास्तमस्माकं मदसुरा रिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वानेन पाहि चापज्यानि स्वनेन च पाच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेन आत्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थ घोराणि तै रक्षास्मा तथा भुवं खड्गशूलगदानि दीनि यानि चास्त्राणि तैम्बिके परबल्लवसङ्गिनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुता सुरेर्दिव्यैर् कुसुमेर्नन्दनोद्भवै अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैर्त्रिदशैर्देव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समस्तान् प्राणतान् सुरान् देव्योवाच वीयतां त्रिदशा सर्वे यदस्मत्तो विवाञ्छितं देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं नियता शत्रुरस्माकं महिषासुर यदि चापि परो देयस्त्वयास्माकं महेश्वरे संस्मृता त्वं नो हिंसेथा परमापदः यस्य मर्त्यस वैरेभिस्त्वं तुष्यत्यमलानने तस्य वितर्धि विभवेर्धनदारादिसम्पदां वृद्धायस्मत् प्रसन्ना त्वं भवेथा सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवीर्जगतोऽर्थे तथात्मनः तथेत्युक्त भद्रकाली बभूवान्तर्हिता नृप इत्येतत् कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रय हितैषिणी पुनश्च गौरीदेहात् सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा निशुम्भयो रक्षणाय च लोकानां देवानाम् उपकारिणी तच्छृणुस्व मयाख्यातं यथावत् कथयामि ते ह्रीं ओं श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः अथ पञ्चमोऽध्यायः ध्यानम् ओं घण्टाशूलहलानि शङ्खमुसले चक्रं धनुसायकम् हस्ताब्जैर्दधतीं धनान्तविलसद् सीतां सुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगता माधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शम्भुदिदैत्यार्दिनीम् ॐ अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमा शक्तिः ब्राह्मणे बीजं सूर्यस्तत्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपदे त्रैलोक्यं यज्ञभागस्य हरिता मदबलाश्रयात् तावेव सूर्यतां तद्वदधिकारं तथैवन्वदम् ओवेरथमथ याम्यं च चक्रादे वरुणस्य च तावेव पवनध्रिं च चक्रतुर्पन्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्या पराजितः हृताधिकारास्त्रिदशास्ताभ्यं सर्वे निराकृतः महासुराभ्यां तां देवीं संसरत्य पराजितं तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवी हिमवन्तं नागेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवः देवाऊचु नमो देव्यै महादेव्यै शिवायै श्रुतं नमः नमः प्रकृत्यै भद्रायै नियता प्राणतस्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दरूपिण्यै सुखायै सततं नमः कल्याणे प्रणतां वृद्धि सिद्धे कुर्मे नमो नमः निरित्ये भूभृतां लक्ष्म्यै सावर्णे ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै ध्रुमायै सततं नमः अतिसौम्यातिरौद्रायै नदास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शाब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति संस्थिता शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनित्या विधीयते नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु चेतनित्याभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनित्याभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सन्तं तस्यै व्याप्तै दिव्यै नमो नमः चित्तिरूपेण या कृत्स्नामेतद्व्याप्ता स्थिता जगत् नमस्तस्यै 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 नमो नमः चित्तिरूपेण या कृत्स्नामेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः चित्तिरूपेण या कृष्णमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुता सुरेण पूर्वमविष्ट संश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सानः
शुभहेतुरीश्वरे शुभानि भद्राण्यभिहन्त सापदः या साम्प्रतं चोद्धत दैत्यतापिते रश्माभिरीशा चशुरैर्नमस्यते या च स्मृता तत्क्षणमे वहन्ति च नः सर्वापदो भक्ति विनम्र मूर्तिभिः ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्थातुमध्याययो ये जाह्नव्या नृपनन्दना सा प्रवृत्तान् सुरान् सभ्रुर्भवद्भिः स्तूयते त्रका शरीरकोशतश्चास्याः समुद्भूता प्रवृत्शिवा स्तोत्रं ममैतद् क्रियता शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यतस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णाभूत् सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया तदोऽम्बिकाम्बरं रूपं बिभ्राणं सुमनोहरं ददर्श चण्डो मुण्डस्य भृत्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भाय साख्याता अतीव सुमनोहरा काव्यास्ते श्रीमहाराज भासयन्ति हिमाचलं नैव तादृक् क्वचित् रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काव्यसौधे विगृह्यतां च सुरेश्वरा श्रीरत्नमतिचारुभङ्गी द्योतयन्ति द्विशक्तिशा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजस्वादिनि वै प्रभु त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावत समानीतो गजरत्नं पुरन्दरात् प्रजापरिजातस्तरुणचायं तथैवोच्चैस्रवाहयः विमानं हंससंयुक्तमेतत् तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदा सिद्धिवेदसोद्भूतं निधिरेष महापद्मा समानीतो धनेश्वरात् किञ्जाकिनीं ददो चाभिर्मालामम्लानपङ्कजां छात्रं ते वारुणं गेहे काञ्चनस्रावि तिष्ठति तथायं स्यन्दनवरो य पुरासित प्रजापते मृत्योरुत्कान्तिदा नाम शक्तिरीश त्वया हृता पाशसलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याधिजाताश्च समस्ता रत्नजातयः वह्निरपि तदो भूतुभ्य मग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्यहरितानि ते स्त्रीरत्नमेषा कल्याणी त्वया स्मन्मास्मान् ह्रियते ऋषिरुवाच निशम्येति वचः शुम्भ सतता चण्डमुण्डयो प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु सततर गत्वा यत्रास्ते शैलो देशेति शोभने सा देवी तां तथा प्राहस्लक्षणं मधुरया गिरा दूतोवाच देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याताज्ञ सर्वासु यशदा देवयोनिषु निर्जदाखिलदैत्यारे सा यदा शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावसानुगः यज्ञभागानहं सर्वा नुपश्नामि पृथक् पृथक् त्रैलोक्ये व्ररत्नानि मम वस्यान्यशिषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं शिरोदमथनोद्भूतमस्वरत्नं ममर्हे उच्चैस्रव ससंज्ञं तं तत् प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मह्येव शोभने श्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सा त्वस्मस्मानुपगच्छ यतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भमुरविक्रमं भजत्वं चञ्चलापाङ्गी रत्नभूता शिवैर्यतः परमेश्वर्यमतुलं प्राप्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्त्वा स तदा देवी गम्भीरान्तः स्मिता जगौ दुर्गा भगवती भद्रा य एतं धार्यते जगद्देव्युवाच सत्यमुक्तं दया च नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपति शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत् क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति मा संग्रामे
यो मे दर्पं व्यपोहति यो मे प्रतिफलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भात्र निशुम्भो वा महासुरः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघुदूत उवाच अवल्लिप्ताप्सिमैवं त्वं देवी ब्रूहि ममाकृतः त्रैलोक्येकः पुमास्तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवा न वै युधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका इन्द्राद्याः सकला देवास्तस्थु रेषा न संयुगे शुम्भादीनां कथं तेषां स्त्री प्रयास्यसि सम्मुखं सा त्वं गच्छ मयि भोक्ता पार्श्वं शुम्भनिशुम्भयो केशागणानिधुरत गौरवामागमिष्यति शशिदेव्युवाच एवं एतद्बलि शुम्भ निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदना लोलिता पुरा सत्वं गच्छ मयोक्तं ते यदेतत् सर्वमादृतः तदा चक्ष्वा सुरेन्द्राय सतयुक्तं करोतु तत् ओम श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्या दूत संवादो नाम पंचमः अथ षष्ठोऽध्यायः ध्यानम् नागाधीश्वरविष्टरां फणिफणोत्तं सुरत्नावली भास्वदेहलतां दिवाकरनिभां नेत्रत्रयोर्भासितां मालाकुण्डकपालनीरजगलकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वर भैरवां कनिलयां पद्मावतीं चिन्तये। ओम ऋषिरुवाच इत्याकर्ण वचो देव्या सदूतो मर्षपूरितः समाचष्ट समागत्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्य मार्कण्ड्यासुरराट् ततः सक्रोध प्राह दैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचना सुत्वं स्वसैन्य परिवारितः तामानय बलाद्दुष्टां केशाकर्षण विफलां तत्परित्राणदः कश्चित् यदि वेवोत्तिष्ठते परः सहन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्तथा शीघ्रं स दैत्यो ध्रुमलोचनः वृतसाष्ट्या सहस्राणामसुराणां मृतं ययो स दृष्ट्वा तं ततो देवीं तुहिनाचलसंस्थितां जगादोच्चये प्रयाहीति मूलं शुम्भनिशुम्भयो न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्ययम्येष केशाकर्षणविफलां दिव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेकं तथा किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तसोऽभ्यवभ्यधावत् तामसूरो धूम्रलोचनः ओङ्कारेणैव तं भस्म सा चकाराम्बिका ततः अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका बवर्षा सायके तीक्ष्णैस्तथा शक्ति परस्वतैः ततो धूर्तशठः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या सवाहनः काश्चित् करप्रवाहाणेन दैत्यानास्येन चापरान् आक्रम्य च धारेण अन्यान् जघान महासुरान् केषाञ्चित् पाटयामास नखै कोष्ठानि केसरे तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्न बाहुशिरसः कृतस्तेन तथा परे पपौचारुधिरं कोष्ठादन्येषां भूतकेसरा क्षणेन तत्बलं सर्वं स्वयं नीतं महात्मना तेन केसरिणा देव्या वाहनेन तिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं चक्षैतं कृत्स्नं देवी केसरिणा ततः चुकोपदैत्यधिपतिः शुम्भ प्रस्फुरिताधरः आज्ञापयामास चतौ चण्डमुण्डो महासुरो हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छ ततः गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहत्यन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम्। ओम श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये निशुम्भ सेनानी धूम्रलोचन वधो नाम षष्ठः अथ सप्तमोऽध्यायः ध्यानम् ओम ध्यायेयं रत्नपीठे सुखकलपठितं शृण्वन्तीं श्यामलाङ्गीं न्यस्ते कान्धिं सरोजे शशिकलधरां वल्लकीं बालयन्तीं कल्हाराबद्धमालां
नियमितविलसद चोलिकां रक्तवक्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासितां ॐ ऋषिरुवाच आज्ञावक्तास्ते ततो दैत्या षण्डमुण्डा पुरोगमः चतुरङ्गबलोपेता ययुरभ्युद्यता युधा ददृशुस्ते ततो देवी निषद्धासां व्यवस्थितां सिंहस्य परिशैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वात्मा तां समादातुमुद्यमं चुक्रुरुद्यतः आकृष्टचापासीधरास् तथा न्ये तत्समीपगः तथा कोपं चकारोच्चेत् रम्बिका तानरीश्वरीन् प्रति कोपेन चास्य वदनं मषीवर्णमभूत् तदा भ्रूकुटे कुटिला तस्या ललाटफलकात् द्रुतं कालीकरालवदना विनिष्क्रान्ता शिपासिनी विचित्रा खड्गवाङ्गधरा नरमाला विभूषणा द्वीपी चर्मपराधि परिधाना शुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नान्दा पूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये च तत्र सुरारिणभक्षयत तं तद्बलं पार्श्वनिग्राहाङ्कुशग्राही योगघण्टा संवितान् समादायैकहस्तेन मुखे चिक्षेपपारणान् तथैव योधं तुरगे रथं सारथिना सह निक्षिप्य वक्त्रे दशनिर्सर्वयन्त्यातिभैरवम् एकं जग्राह केशे सुग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यसुमुसरान्यपोथयत तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरेः मुखेन जग्राह रुषा दर्शनेर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां ममर्दा भक्षया चान्या नन्यासा ताडयत् तथा आशिनां निहता केचित् खड्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राही हतास्तथा क्षणेन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा चण्डोभिदुद्राव तां कालीमभिमतिभीषणां सरवर्षैर्महाभीमिर्भीमाक्षीं तां महासुरः साधयामास चक्रैः मुण्डश्चित्तैः सहस्रशः तानि चक्राण्यनि तानि विषमानि च तन्मुखं बभुर्यथार्विकामानि सुबहुनि घनोदरं ततो जहासा तिरुषा भीमं भैरवनादिनी कालीकरालवक्त्रातर्दुदर्श दशनोज्ज्वला उत्थाय च महांसिंहं देवीं चण्डमधावत विहित्वा चास्य केशेषु शिरस्तेनासीनाच्छिनत् अथ मुण्डोऽभ्यधावत् दृष्ट्वा चण्डं निपातितं तमप्यापातयद् भूमौ सा खड्गाभिहतं रुषा अतशेषं तथा सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह चण्डात् प्रचण्डाट्टहास मिश्रमभ्येत्य चण्डिका मया तवात्रोपहृतो चण्डमुण्डो महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तवानीतो ततो दृष्ट्वा चण्डमुण्डो महासुरो उवाच कालीं कल्याणी ललितं चण्डिकावचा यस्मात् चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि। ओम श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये चण्डमुण्डवधो नाम सप्तमः अथाष्टमोऽध्यायः ध्यानम्। ओम अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशवद्बाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ओम ऋषिरुवाच चण्डे च निहते दैते मुण्डे च विनिपातिते बहुलेषु च सैन्येषु ध्यायितेष्वसुरेश्वरः ततो कोपापराधीन चेतसा शुम्भ प्रतापमान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्यः षडशीति रुदायुधः कम्बूनां चतुराशीतिर्नियन्तु सबलैर्वृतः कोटिवीर्याणि 50
असुराणां कुलानि वै शतं कुलानि भौम्नानां निर्गसन्तो ममाज्ञया कालकादो हृदा मौर्या कालकेयास्तथासुरा यद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्य सुरपति शम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः आयन्तुं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्यास्वनैः पूरयामास धरणी गगनान्तरम् ततः सिंहो महानादमतिवक्रीतवान् नृप घण्टास्वनेन तन्नाद मम्मिका चुप्प बृहदात् धनुर्ज्याहि सिंहघण्टानां नादपूरितदिङ्मुखा निनादैर्भीषणैर्काले जिज्ञे विस्तारितानना तं निनादमुपश्रुत्य दैत्यसैन्य चतुर्दिशां देवी सिंहस्तथा काली सरोषैः परिवारितः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवायामरसिंहान मदिवीर्य बलान्वितः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य तथक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैः चण्डिकां ययुः यस्य देवस्य तद्रूपं यथा भूषणवाहनम् तद्वदेवहि तत्शक्तिरसुरान् युद्धुमाययो हंसयुक्तविमानाग्रे साक्षात्सूत्रकमण्डलुः आयाता ब्रह्मण शक्तिर्ब्राह्मणी माधिभीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहीवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूर वरवाहना युद्धुमभ्याययो दैत्या नम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडो परिसंस्थिता शङ्खचक्रदा सङ्ग खड्गहस्ताभ्युपाययो यज्ञावराह मधुलं रूपं या बिभ्रतो हरेः शक्तिसाप्याययो तत्र वाराहिं बिभ्रतितनुम् नारसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र शटाक्षेप क्षिप्त नक्षत्र संहितः वज्रस्तथैव इन्द्रे गजराजो परिस्थिता प्राप्ता सहस्रनयना यथा सतैव सा ततः परिवृतस्ताभिरीशानो देवशक्तिभिः अन्यन्तामसुरा शीघ्रं मम वृत्त्याः चण्डिकां ततो देवी शरीरात्तु विनिष्क्रान्ता तिभीषणा चण्डिका शक्तिरत्युग्रा शिवा सतनिनादिने सा चाह धूम्रा जटिला मिशानामपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयो ब्रूहि शुम्भं निशुम्भं च दानवावती गर्वितौ चेचान्ये दानवास्तत्र युद्धाय समुपस्थिता त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रायात पातालं यदि जीवितुमिच्छथ बलाबले पदथ चेत् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मत्शिवः पीशितेन वा यतो नियुक्तो दैत्येन तया देव्या शिवा स्वयं शिवदूतीति लोकेऽस्मि ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातं महासुरः अमरसा पुरिता जग्मुर् यत्र कात्यायनी स्थिता तथा प्रथममेवाग्रे सरशक्तिष्टिभिः वर्षोरुद्धतामर्षास्तां देवी ममरारयः सा च तान् प्रहितान् बाणान् शूलशक्ति परस्वधान् चिच्छेदलीलया माता धनुर्मुक्तिर्महेषुभिः तस्याग्रतस्तथा काली शूलपात विदारितान् खड्वाङ्गपोथितासारिन् कुर्वती व्यचरत तथा कमण्डलु जलाक्षेप हतवीर्यान् हतोजसः ब्रह्माणि चाकरोच्छत्रुन् तेन स्मधावति माहेश्वरे त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यानञ्जघान कौमारी तथा शक्त्या तिकोपना ऐन्द्री कुलीसपातेन शतशो दैत्यदानवः पेतुर्विदारितः पृथ्व्यां रुधिरोह प्रवर्षिणीः तुण्डप्रहार विध्वंसा त्रंष्टाग्रस्त वक्षसः वराहमूर्त्या न्यपतश्चक्रेण च विदारितः नखिर्विदारिताश्चान्यान् भक्षयन्ति महासुरान् नारसिंहिं चचराज्ञो जो नदा पूर्णा दिगम्बरा
चण्डाट्टहासैरसुरा शिवद्वितीयाभिदूषितः पेतु पृथिव्यां पतितास्ताः सखा दाथसा तथा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विधिर्विविधैर्धेनुसूदैर्वारिसैनिकः पालयन् परान् दृष्ट्वा दैत्यान् मातृगणार्दितान् युद्धोमभ्यायो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दु यदा भूमौ पतत्यस्य शरीरतः पतति मेदिन्यां तत्प्रमाणस्तदासुरः युद्धे च सगदापाणिरिन्द्रियशक्त्या महासुरः ततस्सेन्द्रिये स्ववज्रेण रक्तबीजमताडयत कुलीसेना हतस्यासु बहुशुश्रावशोणितं समुत्तस्थो ततो योधास्तद्रूपास्तत्पराक्रमः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषा जातस्तद्वीर्यबलविक्रमः ते चापि युधुस्तत्र पुरुषा रक्तसम्भवा समं मातृभिरत्युग्र शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा बवाह रक्तं पुरुषा ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजनाघानः गदया ताडयामास ऐन्द्रितमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रसु जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शाक्त्या जघान कौमारी वराहि च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्य सर्वा एवाहानात् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तो हस्तेन संसद सोऽसुरः तैस्सासुराश्रिक सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमा जग्मुरुत्तमं तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्रहासत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मत्शस्त्रपादसम्भूतात् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्य क्षणरक्तो गमिष्यति भक्ष्यमाणास्तया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम् मुखेन काली जग्रेह्ये रक्तबीजस्य शोणितं ततो सा वा जघानाथ गदया तत्र चण्डिकां न चास्याद्वेदनं चक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहात् तु बहुशुश्रावशोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता एष्या रक्तपातान् महासुरः ताश्च खादाथ चामुण्डा पपोतस्य शोणितं देवी शूलेन वज्रेण बाणैरसिभिर्वृष्टिभिः जघान रक्तबीजं तं चामुण्डापि शोणितं सपपात महामही पृष्ठे शस्त्रसङ्घ समाहतः निरक्तस्य महीपाल रक्तबीजो महासुरः ततस्ते ते हर्षमतुल मवापुस्त्रे दशा नृप तेषां मातृगणो जातो न नर्तां श्रीमदोद्धतः ओम श्री मार्कण्डेय पुराणे सावर्णिके मनोन्तरे देवी महात्म्ये रक्तबीज वधो नामाष्टमः। अथ नवमोऽध्यायः ध्यानम् बन्धूककाञ्चन निभं रुचिराक्षमालां पाशाङ्कुशो वरदां निजबाहुदण्डे बिभ्राणमिन्दु सकलाभरणं त्रिनेत्र मर्धाम्बिके समनिशं वपुराश्रयामि। ओम राजोवाच विचित्रमिदमाख्यातं भगवन् भवतां मम देव्याः सरितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्चेष्याम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिरुवाच चकार कोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च अतिस्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुरः सुरः सन्दष्टोष्ट फुटा क्रुद्धा हन्तुं देवीमुपाययुः आजगाम महावीर्य शुम्भोऽपि स्वबलैर्वृतः
निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः ततो युद्धमतीवासीद देव्या शुम्भनिशुम्भयोः सरवर्षमतिवुग्रं मेघयोरिव वर्षतुः चिच्छेदास्तान् शरास्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास साङ्गेषु सहस्रोभैरसुरेश्वरो निशुम्भो निशितं खड्गं चर्मवचादाय सुप्रभम् अताडयन् मूर्ध्निसिंहं देव्या वाहनसमुत्तमं ताडिते वाहने देवी शूरप्रेणा सीमुत्तमं निशुम्भस्य शुचिच्छेद चर्म चाप्यष्टक चन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपशोऽसुरः तामप्यस्य द्विधा चक्रेणाभिमुखागतां कोपाद्मातो निशुम्भोऽथ शूलं जग्राह दानवः अयन्तं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविद्याथ गतां दुषोऽपि चिक्षेप चण्डिकां प्रति सापि देवी त्रिशूलेन भिन्ना भस्मत्तमा गता ततः परशुहस्तं तमायन्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले तस्मिन् निपातिते भूमौ निशुम्भे भीमविक्रमे भ्रायर्तावितीव संक्रुद्ध प्रयतो हन्तुमम्बिकां सरथस्तथात्युच्चैर्गृहीता परमायुधे भ्रूजैरष्टाभिरतुलै व्याप्ता शेषं बहो नभः तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्यात् शब्दां चाभिधनुश्च चकारातिव दुःसहम् पुरयामास कुम्भो निजघण्टा स्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना ततः सिंहो महानादैस्त्यजितेव महामदेः पूरयामास गगनं गां तथैव दिशो दश ततः कालिसमुत्पत्य गगनं स्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिता अट्टाट्टहासमशिवं शिवदूती चकार ते शब्दैरसुरास्त्रेषु शुम्भकोपं परं ययो दुरात्मतिष्ठेति व्याजहाराम्बिका यदा तदा जयत्यभिहितं देवैराकाशसंस्थितेः शुम्भेनागत्य सा या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाः सा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनि स्वनो घोरो जितवानवनीपते शुम्भमुक्तान् शरान् देवी शुम्भस्तत्प्रहिताप्सरान् चिच्छेद स्वशरेरुग्रे सदस्योऽथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतं सतता भीतो भूमौ मूर्छितो निपपातः ततो निशुम्भ सम्प्राप्ये चेतनामार्तकारमुखः आजगान शरैर्देवीं कालीं केसरिणं तथा पुनश्च कृत्वा बहुना मयुतं दजनुजेश्वरः शक्रायुधेन दितिजच्छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गादिनाशिनी चिच्छिदतानि चक्राणि स्वशरैः सायकास्तान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभिधावत वै हन्तुं दैत्यसेना समावृतः तस्या पतत एवासु गदां चिच्छेद चण्डिका खड्गेन सितधारेण शूलं समाददे शूलहस्तं समायान्तं निशुम्भ ममरार्दनं हृदि बिभ्यादशूलेन वेगाद्विद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्नि सत्स्थितोपरः महाबल महावीर्यस्तिष्ठेति पुरुषोदशवदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवत ततः शिरच्छिच्छेद खड्गेन ततो सा वपतत भुवि ततः सिंहस्य खादोग्रं दृष्टाक्षूणशिरोधरान् असुरास्तथा काली शिवदूती तथा पुरान् कौमारी शक्तिभिर्भिन्नः केचिदन्येषुर्महासुरः ब्रह्माणि मन्त्रपूतेन त्वयेनान्ये निराकृतः माहेश्वरी त्रिशूलेन भिन्ना पेतुस्तथा परे वाराही तुण्डघातेन केचित् चूर्णे कृता भुवि खड्गं चक्रेण वैष्णव्या दानवाकृतः वज्रेण चैन्द्रे हस्ताग्र विमुक्तेन तथा परे केचिद् विनेषुरसुरः केचिन्नष्टा महाहवात् भक्षिताश्च परे काली शिवदूती मृगाधिपैः। ओम श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये निशुम्भवधो नाम नवमः।
अथ दशमोऽध्यायः ध्यानम्। ॐ उत्तप्त हेमरुचिरां रविचन्द्रवह्नि नेत्रां धनुस्सरयुतां कृतपाशशूलं सारम्यैर्भुजैः सरतिं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम्। ओम ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंमितम् अन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीत वचः वलावल्लेपादुष्टे त्वं मा दुर्गे गर्वह्वाहवः अन्यासां बलमाश्रित्य युध्यस्येयातिमानिनि। देव्युवाच एकैवाहं जगत्यत्र द्वितीया का मम परा पश्येददृश्यमह्येव विशन्त्यो मद्विभूतयः। ततः समस्तास्तदेव्यो ब्रह्मणि प्रमुखालयं तस्या देव्यस्तनो जग्मु रेकेवासीत् तदाम्बिका। देव्युवाच अहं विभूत्या बहुभिर्हद्रूपैर्यदा स्थितः तत्संहृतं एकैव तिष्ठाम्याजो शिरो भव। ऋषिरुवाच तथा प्रवृते युद्धं देव्या शुम्भस्य शुभयोः पश्यतां सर्वदेवानाम् असुराणां च दारुणं सरवर्षैः शितैः शस्त्रे तथा स्त्रैर्षैव तारुणे तयोर्युद्धमभूत् भूयः सर्वलोकभयङ्करम्। दिव्यान्यस्त्राणि सततसो मुमुचे यान्यथाम्बिका भवञ्जातातिदैत्यन्त्र तत्प्रतिघातकर्तृभिः मुक्तानि तेन शास्त्राणि दिव्यानि परमेश्वरी भवञ्जालिलैरुग्रः हुङ्कारोच्चारणादिभिः ततः सरस्वतीर्देवी माच्छादयत सोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचोचेषुभिः छिन्ने धनुषि दैत्येन्द्र तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम्। तथा खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत् तथा देवीं दैत्यानामधिपेश्वरः तस्यापपद्वेवासु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैः स्थितैर्बाणैः शर्मचार्ककरामलम् अताश्वसतता तथा दैत्यस्यिन्नान् धन्वा विशारथिः जग्राहमुद्गरं घोरमम्बिका निधनोद्यमः द्यतः चिच्छेदापतस्तस्य मुद्गरं निशिते सर्हे तथापि सोऽप्य धावत तां मुष्टिं मुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यां स्तं चापि सा देवी तलेन रस्य ताडयत तलप्रहारभिहतो निपपातमहीतले स दैत्यराज सहसा पुनरेव रथोत्थितः उपत्य च प्रधियोचैर्देवी गगनमास्थिता तत्रापि सा निराधारा युधे तेन चण्डिका नियुद्धं खेतदा दैत्यश्चण्डिका च परस्परं चक्रतु प्रथमं सिद्धि मुनि विस्मयकारकम् अतो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सा उपात्य भ्रामयामास चिक्षेप धरणिदले सक्षिप्तधरणिं प्राप्य मुष्टिमुद्यम्य वेगितः अव्यथावत् दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्वा शूलेन वक्षसि सगतासु पपातोर्व्यां देवी शूलाग्रविक्षपः चालयन् सकलां पृथ्वीं सा द्विदीपां सपर्वताम्। तथा प्रसन्नमखिलम् आते तस्मिन् दुरात्मनि जगत्स्वास्थमतीवाथ वाप निर्मलं च भवन्नभा उत्पादमेधा शुल्काये प्रागाशस्ते समं ययुः सरितो मार्गवाहिन्यस्तथा शस्तत्र पातिते ततो देवगणा सर्वे हर्षनिर्भरमानसः बभूवुर्निहत तस्मिन् गन्धर्वालितं जगो अवादयस्तथैवान्ये नृतुश्चाशरोगणः वपुः पुण्यस्तथा वाता सुप्रमो भूतदिवाकरः ज्वज्वलुश्चान्नयः शान्ता शान्ता दिग्जानितस्वनः। ओम श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भवधो नाम दशमः अथ एकादशोऽध्यायः ध्यानम्। ओम बाल रविद्युतिमिन्दो किरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेर मुखिं वरदाङ्कुशपाश भीतिकरां प्रभजे भुवनेशिम्। ओम ऋषिरुवाच देव्या हते तत्र महासुरेन्द्रेन्द्रासुरः वह्नि पुरोगमास्तां कात्यायनीं तुष्टुवोरिष्टलाभात् विकासि वक्त्राब्ज विकासितासः देवी प्रपन्नार्तिहरे प्रसीद मातर जगतोऽखिलस्य
प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण ततः यतः स्थितासि अपां स्वरूपस्थितिस्थितया त्वयैता दाप्यायते कृष्णमलङ्घ्य वीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवी समस्तमेतद् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्या समस्तास्तव देवी भेदः स्त्रियः समस्ता सकला जगत्सु त्वयैकया पूरितमव्ययेतद् का ते स्तुतिः स्तव्यपरा परोक्तिः सर्वभूत यदा देवी स्वर्गमुक्ति प्रदायिनी त्वं सुधास्तु का वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमोस्तुते कालकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्यो परतौ शक्ते नारायणी नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते सृष्टिस्थिति विनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोस्तुते शरणागत दीनार्थ परित्राण परायणे सर्वस्यातिहरे देवी नारायणी नमोस्तुते अंशयुक्त विना विमानस्ते ब्रह्मणी रूपधारिणी कौशाम्भ क्षरिके देवी नारायणी नमोस्तुते त्रिशूलचन्द्राहि धरे महावृष भवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते मयूरा कुकुटावृते महाशक्ति धरे नगे कौमारी रूप संस्थाने नारायणी नमोस्तुते शंखचक्रगदाश्रांग गृहीता परमायुधे प्रसिद्ध वैष्णवी रूपे नारायणी नमोस्तुते गृहीतोग्र महाचक्रे द्रंष्टो धृता वसुंधरे वराहरूपिणी शिवे नारायणी नमोस्तुते नृसिंहरूपिणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राण सहिते नारायण नमोस्तुते किरीटिनी महावज्रे सहस्रनयनोज्ज्वले वित्रप्रहारहणे चैन्द्री नारायणी नमोस्तुते शिवदूती स्वरूपेण हत दैत्य महाबले घोररूपे महारावे नारायणी नमोस्तुते द्रंष्टाकरालवदने शिरोमाला विभूषणे चामुण्डमुण्डमहने नारायणी नमोस्तुते लक्ष्मी लज्जे महाविद्ये श्राद्धे पुष्टिस्वधे ध्रुवे महारात्रि महाविद्ये नारायणी नमोस्तुते मेधे सरस्वती द्वारे भूति वा भ्रमे तामसी नियते त्वं प्रसीदेसि देशे नारायणी नमोस्तुते सर्वस्वरूपिणे सर्वेशे सर्वशक्ति समन्विते भयभ्यस्त्राहिं नो देवी दुर्गे देवी नमोस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कातेनि नमोस्तुते ज्वालाकरालमत्युग्र मशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोस्तुते हीनास्ति दैत्यतेजांसि स्वनेना पूर्य या जगत् सा घण्टा पातु नो देवी पापेभ्यो नः सुतानि वा असुरा श्रीगुवसा पङ्क चर्चितते करज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नता वयम् अरोगनाशे सानपं हंसिस्तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वमाश्रितानां न विपन्नराणां त्वमाश्रिता ह्याश्रयतां प्रयान्ति एतत् कृतं यत् कथनं त्वयाद्य धर्माद्विषां देवी महासुराणां रूपेण एवैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत् प्रकरोति कन्या विद्यासु शास्त्रेषु विवेकदीपेद्याद्येषु वाक्येषु चकात्तदन्या मम त्वगर्ते तिमहान्धकारे विभ्रामयत्ये तततीव विश्वं रक्ष्यांसि यो यत्रोऽस्गविपाश्च नागा यत्रारयो दस्युबलानि यत्र दानालो यत्र तथा मध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरि त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवति भवन्ति विश्वाश्रयो श्रयाये त्वयि भक्ति नम्रा देवी प्रसीद परिपालनोरिभीते नित्यं यथा सुरवधा दधुनैव सद्या पापानि सर्वजगतां प्रशमं नयासु उत्पादका पाकजनिताश्च महोपसर्गान् प्रणातानां प्रसिद्धत्वं देवी स्वार्थिहारिणी त्रैलोक्यवासिनी मीड्ये लोकानां वरदा भव देव्युवाच वरदाहं सुरगणा वरं यन्मनसेच्छाथ तं शृणुध्वं प्रयच्छामि जगतामुपकारकं देवाऊचुः सर्वबालप्रशमनं त्रैलोक्यस्याखिलेश्वरं स्वरे एवमेव त्वया कार्यमस्मदैर्विनाशनं देव्युवाच वैवस्वतेन्दरे प्राप्ते 28 मे युगे शुम्भो निशुम्भश्चैव
न्याभूतपत्स्येते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्थो नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वै प्रचित्तास्तु दानवान् भक्षयन्त्याश्च तानुग्रान् वै प्रश्चित्तान् महासुरान् रक्तदन्ता भविष्यन्ति दाडिमे कुसुमोपमः ततो मां देवता स्वर्गे मध्यलोके च मानवः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकाम् भूयश्च शतवार्षिक्या मनावृष्ट्या मनम्भसि मुनिभिः संसदा भूमौ सम्भविष्याम्ययो निजा ततः सतेन नेत्राणां निरीक्ष्यिष्यामि यन्मुनिं कीर्तयिष्यन्ति मनुजाः सतक्षीमीति मां ततः ततोऽहमखिलं लोकमात्मा देह समुद्भवः भवे भरिष्यामि सुरा साकैरावृष्टे प्राणधारके साकं भरेति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यं असुरं दुर्गादेवेति विख्यातं तन्मे नाम भविष्यति पुनः साहं यदा भीमं रूपं कृत्वा हिमाचले रक्ष्यांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे तुष्यन्त्यानामूर्तयः भीमादेवेति विख्यातं तन्मे नाम भविष्यति यदा ऋणाख्यत्रैलोक्ये महावान्हां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्येय षट्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरम् भ्रामरिति च मां लोकास्तदा तुष्यन्ति सर्वतः इत्थं यदा बाधा दानवोत्था भविष्यति तदा वतीर्याहं करिष्याम्यरिसंशयम् ॐ श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्या स्तुतिर्नामैकादशः अथ द्वादशोऽध्यायः ध्यानम् ॐ विद्योद्दामसमप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिगर्भालखेटविलसद हस्ताभिरासेवितां हस्ते चक्रगदा शिखेटविशिखां सापं गुणं तर्जनीं बिभ्राणां मनलित्मिकां श्रीधरं दुर्गां त्रिनेत्रां भजे ॐ देव्युवाच एभिस्तवैस्तमां नित्यां स्तोष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्याम्य संशयं मधुकैटवनाशं च महिषासुरघातनं कीर्तयिष्यन्ति एतद्वद वधं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति दैव ये भक्त्या मम माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापदः भविष्यति न दारिद्र्यं न चैवेष्टावियोजनम् शत्रुतो न भयं तस्य दस्युतो वा न राजतः न शास्त्रानलातो योगात् कदाचिदहं भविष्यति तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं सदा भक्त्या परं स्वस्त्ययनं हि तदा उपसर्गा न शेषास्तु महामारी समुद्भवान् तथा त्रिविधमुत्पादं माहात्म्यं समायेन मम यत्रैतत् पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम् बलिप्रदाने पूजयामग्निकार्ये महोत्सवे सर्वं ममेतत्सरितामुच्चार्यं श्राव्यमेव च जनता जानता वापि बलिपूजां तथा कृतां प्रतिशिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां मामैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वबाधभिर्मुक्तो धनधान्य सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममेतन्माहात्म्यं तथा स्तोत्पत्तयः शुभा पराक्रमं च युद्धेषु जायते निर्भयः पुमान् रिपवः संशयं यान्ति कल्याणं चोपपद्यते नन्दते चकुलं पुंसां माहात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम उपसर्गासमं यान्ति ग्रहपीडाश्च दारुणः दुःस्वप्नं च इन्द्रियैर्दृष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं संघातभेदे च नृणां मैत्रीकरणमुत्तमं दुर्वृत्तानां शेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनाद्देवसानाशनं सर्वं ममेतन्माहात्म्यं मम सत्निधिकारकं पशुपुष्पार्घभूपैश्च गन्धादीपैस्तथोत्तमे विप्राणां भोजनैर्होमः प्रोक्षणीयैर्हारहन्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या
प्रतिर्मे क्रियते सास्मिन् सकृत सुचरिते श्रुते श्रुतं हरति पापानि तथा आरोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं तन्मे दुष्टा दैत्ये निवर्हणं तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तु यत्तुतयो याश्च ब्रह्मर्षिभिः कृतः ब्राह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्यप्रान्तरे वापि दानवाग्नि परिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्यो अबध्यो बन्धगतोऽपि वा घूर्णितो वा तन सितपाते महार्णवे पतत्सु चापि शस्त्रेषु संग्रामे भ्रीसदारुणे सर्वबाधासु घोरासु वेदानाभ्यर्दितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत सङ्कटां मम प्रभावात् सिंहाद्या दस्यवो वैरिणीस्तथा दूरादेव पालायन्ते स्मरन्तश्चरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तर्धीयता तेऽपि देवा निरातङ्का स्वाधिकाराणि यथा पुरा यज्ञाभागभुजा सर्वे चक्रुर्विनिहतारय दैत्याश्च देव्यनिहते शुम्भादेव रिपो युधि जगद्विध्वंसिनी तस्मिन् मोहग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषा पातालमायुयुः एवं भगवती देवी सान्निध्यापि पुनः पुनः सम्भूय कुरुते भूपजगतः परिपालनं तैर्तन्मोह्यते विश्वं सैव विश्वं प्रसूयते याचिता च विज्ञानं तुष्टहृद्यं प्रयच्छते व्याप्तं तै तत् सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्य महामाले महामारे स्वरूपया शैव्यकाले महामारे शैव सृष्टिर्भवत्यजा स्थितिं करति भूतानां शैवकाले सनातने भवकाले नृणां शैव लक्ष्मीर्वृद्धि प्रदागृहे शैवाभावे तथा लक्ष्मीर्विनाशायोपजायते श्रुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्राश्च मतिं धर्मे गतिं शुभाम्। ओम श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये फलस्तुतिर्नाम 12 अथ 13 ध्यानम्। ओम बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीति धारयन्तीं शिवां भजे। ओम ऋषिर्वाते तत्र कथितं भूपा देवी महात्म्यमुत्तमम्। एवं प्रभावा सा देवी यैदं धार्यते जगद विद्या तथैव क्रियते भगवद् विष्णुमायया त्वया त्वे मे सवैश्यश्च तवैमान्ये विवेकिनः मुह्यन्ते मोहिताश्चैव मोहयमिष्यन्ति चापरे तामुपैहिति महाराज शरणं परमेश्वरे आधाधिता सैव नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा श्रुतः स नराधिपः प्रणिपत्य महाभागं तं विषं संस्थितव्रतं निर्विणोति ममत्वेन राज्याप्रहरणेन च जगाम सद्य तपसे स च वैश्यो महामुने संदर्शनार्थमम्बाया नदीपूलिन संस्थितः स च वैश्यस्तपस्तेपे देवी सूक्तं परं जपन् तस्मिन् पुलिने दिव्या कृत्वा मूर्तिं महिमयीम् अर्हणां चक्रतुस्तस्या पुष्पधूपाग्नितर्पणे निराहारौ यताहारौ तन्मनस्को समाहितो ददतुस्तो बलिं चैव निजगात्रा सुकृच्छितम् एवं समाराधयतो स्त्रीभिर्ये शर्यतात्मनः परितुष्ट जगद्धात्री प्रत्यक्षं प्राह चण्डिका देव्युवाच यत् प्रार्थ्यते त्वया भूप त्वया च कुलनन्दनः मत्तस्तत् प्राप्यतां सर्वं प्रदुष्टा ददामि तत्। मार्कण्डेय उवाच ततो बभ्रेत् नृपो राज्यमविभ्रम्यस्यन्यजन्मनि अत्रैव च निजं राज्यम् अतः शत्रुबलं बलात् सोऽपि वैश्य ततो ज्ञानं बभ्रे निर्वीणमानसः ममेत्यहमीति प्राज्ञा सङ्गविच्युतिकारकं देव्युवाच स्वल्पैरहोर्भिर्नृपते स्वं राज्यं प्राप्यते भवान् हत्वा रिपुनस्खलितं तव तत्र भविष्यति मृतश्च भूयसं प्राप्य जन्मदेवाद्विपस्वतः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवर्य त्वया यश्च वरोस्मतोऽभिवाञ्छितः तं प्रयच्छामि संसिद्धिर्तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति तत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यमभीष्टुता
एवं दिव्य वरम लब्धा सुरथा क्षत्रियर्षभः सूर्या जन्म समासाद्य सावर्णिर्भविता पुन्मनुः एवं दिव्या वरम लब्ध्वा सुरथा क्षत्रियर्षभः सूर्या जन्म समासाद्य सावर्णिर्भविता मनुः एवं दिव्या वरम लब्ध्वा सुरथा क्षत्रियर्षभः सूर्या जन्म समासाद्य सावर्णिर्भविता मनुः क्लीं ओम श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सुरथा वैश्ययोर्वर प्रदानं नाम त्रयोदशः।